प्रिय भक्तों नमस्कार। शनिवार के दिन शनि देव की स्तुति का बड़ा ही महत्व है। इस नए साल के पहले शनिवार से आप शनि स्तोत्र का पाठ करने का आरंभ कर सकते हैं। शनि स्तोत्र के प्रतिदिन पाठ या श्रवण से 7.5 और ढैया से मुक्ति मिलती है। यदि किसी व्यक्ति पर शनि की 7.5 या ढैया चल रही हो और ऐसे में यदि कोई व्यक्ति शनि स्तोत्र का पाठ या श्रवण करता है तो उसे शनि के प्रकोप से काफ़ी जल्दी मुक्ति मिल जाती है। तो चलिए आज के इस वीडियो में हम दशरथ के शनि स्तोत्र का 11 बार पाठ शुरू करते हैं। ओम सं शनैश्चराय नमः। नमः कृष्णाय नीलाय शितिकंठ निभाय च नमः कालाग्निरूपाय कृतांताय च वै नमः। नमो निमांसहेदाय दीर्घश्मश्रुजटाय च नमो विशालनेत्राय शुष्कोदर्भयाकृते नमः पुष्कलगात्राय स्थूलोरोणथ वै नमः। नमो दीर्घाय शुष्काय कालद्रष्ट नमोऽस्तु ते। नमस्ते कोटराक्षाय दुर्नरीक्षाय वै नमः। नमो घोराय रौद्राय भीषणाय कपालिने नमस्ते सर्वभक्षाय वलिमुखाय नमोऽस्तु ते। सर्वपुत्र नमस्तेस्तु भास्करे भयदाय च अघोदृष्टिः नमस्तेस्तु संवतर्क नमोऽस्तु ते। नमो मन्दगते तुभ्यं निरिस्त्रणाय नमोऽस्तु ते। तपसा दग्धदेहाय नित्यं योगरताय च नमो नित्यं क्षुधार्ताय अतृप्ताय च वै नमः। ज्ञानचक्षुर्नमस्तेस्तु कश्यपात्मजसूनवे तुष्टो ददासि वै राज्यं रुष्टो हसि तत्क्षणात्। देवासुरमनुष्याश्च सिद्धिविद्याधरोरगः त्वया विलोकिताः सर्वे नासंयान्ति समूलतः। प्रसाद कुर्मे देव वाराहोऽहमुपागत एवं स्तुतस्तदसरि ग्रहराजो महाबलः। ॐ सं शनैश्चराय नमः। नमः कृष्णाय नीलाय शितिकंठ निभाय च नमः कालाग्निरूपाय कृतांताय च वै नमः। नमो निमांसहेदाय दीर्घश्मश्रुजटाय च नमो विशालनेत्राय शुष्कोदर्भयाकृते नमः पुष्कलगात्राय स्थूलोरोणथ वै नमः। नमो दीर्घाय शुष्काय कालद्रष्ट नमोऽस्तु ते। नमस्ते कोटराक्षाय दुर्नरीक्षाय वै नमः। नमो घोराय रौद्राय भीषणाय कपालिने नमस्ते सर्वभक्षाय वलिमुखाय नमोऽस्तु ते। सर्वपुत्र नमस्तेस्तु भास्करे भयदाय च अघोदृष्टिः नमस्तेस्तु संवतर्क नमोऽस्तु ते। नमो मन्दगते तुभ्यं निरिस्त्रणाय नमोऽस्तु ते। तपसा दग्धदेहाय नित्यं योगरताय च नमो नित्यं क्षुधार्ताय अतृप्ताय च वै नमः। ज्ञानचक्षुर्नमस्तेस्तु कश्यपात्मजसूनवे तुष्टो ददासि वै राज्यं रुष्टो हसि तत्क्षणात्। देवासुरमनुष्याश्च सिद्धिविद्याधरोरगः त्वया विलोकिताः सर्वे नासंयान्ति समूलतः। प्रसाद कुर्मे देव वाराहोऽहमुपागत एवं स्तुतस्तदसरि ग्रहराजो महाबलः। ॐ सं शनैश्चराय नमः। नमः कृष्णाय नीलाय शितिकंठ निभाय च नमः कालाग्निरूपाय कृतांताय च वै नमः। नमो निमांसहेदाय दीर्घश्मश्रुजटाय च नमो विशालनेत्राय शुष्कोदर्भयाकृते नमः पुष्कलगात्राय स्थूलोरोणथ वै नमः। नमो दीर्घाय शुष्काय कालद्रष्ट नमोऽस्तु ते। नमस्ते कोटराक्षाय दुर्नरीक्षाय वै नमः। नमो घोराय रौद्राय भीषणाय कपालिने नमस्ते सर्वभक्षाय वलिमुखाय नमोऽस्तु ते। सर्वपुत्र नमस्तेस्तु भास्करे भयदाय च अघोदृष्टिः नमस्तेस्तु संवतर्क नमोऽस्तु ते। नमो मन्दगते तुभ्यं। निरिस्त्रणाय नमोऽस्तु ते। तपसा दग्धदेहाय नित्यं योगरताय च नमो नित्यं क्षुधार्ताय अतृप्ताय च वै नमः। ज्ञानचक्षुर्नमस्तेस्तु कश्यपात्मजसूनवे तुष्टो ददासि वै राज्यं रुष्टो हसि तत्क्षणात्। देवासुरमनुष्याश्च सिद्धिविद्याधरो रगः त्वया विलोकिताः सर्वे नासंयान्ति समूलतः। प्रसाद कुर्मे देव वाराहोऽहमुपागत। एवं स्तुतस्तदसरि ग्रहराजो महाबलः। ॐ सं शनैश्चराय नमः। नमः कृष्णाय नीलाय शितिकण्ठनिभाय च नमः कालाग्निरूपाय कृतान्ताय च वै नमः। नमो निमांसहेदाय दीर्घश्मश्रुजटाय च नमो विशालनेत्राय शुष्कोदर्भयाकृते नमः पुष्कलगात्राय स्थूलोरोणैथ वै नमः। नमो दीर्घाय शुष्काय कालद्रष्ट नमस्तु ते। नमस्ते कोटराक्षाय दुर्नरीक्षाय वै नमः। नमो घोराय रौद्राय भीषणाय कपालिने नमस्ते सर्वभक्षाय वलिमुखाय नमोऽस्तु ते। सर्वपुत्र नमस्तेस्तु भास्करे भयदाय च अघोदृष्टिः नमस्तेस्तु संवतर्क नमोऽस्तु ते। नमो मन्दगते तुभ्यं निरिस्त्रणाय नमोऽस्तु ते। तपसा दग्धदेहाय नित्यं योगरताय च नमो नित्यं क्षुधार्ताय अतृप्ताय च वै नमः। ज्ञानचक्षुर्नमस्तेस्तु कश्यपात्मजसूनवे तुष्टो ददासि वै राज्यं रुष्टो हसि तत्क्षणात्। देवासुरमनुष्याश्च सिद्धिविद्याधरो रगः त्वया विलोकिताः सर्वे नासंयान्ति समूलतः। प्रसाद कुर्मे देव वाराहोऽहमुपागत। एवं स्तुतस्तदसरि ग्रहराजो महाबलः। ॐ सं शनैश्चराय नमः। नमः कृष्णाय नीलाय शितिकण्ठनिभाय च नमः कालाग्निरूपाय कृतान्ताय च वै नमः। नमो निमांसहेदाय दीर्घश्मश्रुजटाय च नमो विशालनेत्राय शुष्कोदर्भयाकृते नमः पुष्कलगात्राय स्थूलोरोणैथ वै नमः। नमो दीर्घाय शुष्काय कालद्रष्ट नमोऽस्तु ते। नमस्ते कोटराक्षाय दुर्नरीक्षाय वै नमः। नमो घोराय रौद्राय भीषणाय कपालिने नमस्ते सर्वभक्षाय वलिमुखाय नमोऽस्तु ते। सर्वपुत्र नमस्तेस्तु भास्करे भयदाय च अघोदृष्टिः नमस्तेस्तु संवतर्क नमोऽस्तु ते। नमो मन्दगते तुभ्यं निरिस्त्रणाय नमोऽस्तु ते। तपसा दग्धदेहाय नित्यं योगरताय च नमो नित्यं क्षुधार्ताय अतृप्ताय च वै नमः। ज्ञानचक्षुर्नमस्तेस्तु कश्यपात्मजसूनवे तुष्टो ददासि वै राज्यं रुष्टो हसि तत्क्षणात्। देवासुरमनुष्याश्च सिद्धिविद्याधरो रगः त्वया विलोकिताः सर्वे नासंयान्ति समूलतः। प्रसाद कुर्मे देव वाराहोऽहमुपागत। एवं स्तुतस्तदसरि ग्रहराजो महाबलः। ॐ सं शनैश्चराय नमः। नमः कृष्णाय नीलाय शितिकण्ठनिभाय च नमः कालाग्निरूपाय कृतान्ताय च वै नमः। नमो निमांसहेदाय दीर्घश्मश्रुजटाय च नमो विशालनेत्राय शुष्कोदर्भयाकृते नमः पुष्कलगात्राय स्थूलोरोणैथ वै नमः। नमो दीर्घाय शुष्काय कालद्रष्ट नमोऽस्तु ते। नमस्ते कोटराक्षाय दुर्नरीक्षाय वै नमः। नमो घोराय रौद्राय भीषणाय कपालिने नमस्ते सर्वभक्षाय वलिमुखाय नमोऽस्तु ते। सर्वपुत्र नमस्तेस्तु। भास्करे भयदाय च। अघोदृष्टिः नमस्तेस्तु संवतर्क नमोऽस्तु ते। नमो मन्दगते तुभ्यं निरिस्त्रणाय नमोऽस्तु ते। तपसा दग्धदेहाय नित्यं योगरताय च। नमो नित्यं क्षुधार्ताय अतृप्ताय च वै नमः। ज्ञानचक्षुर्नमस्तेस्तु कश्यपात्मजसूनवे। तुष्टो ददासि वै राज्यं रुष्टो हसि तत्क्षणात्। देवासुरमनुष्याश्च सिद्धिविद्याधरो रगः। त्वया विलोकिताः सर्वे नासंयान्ति समूलतः। प्रसाद कुरु मे देव वाराहोऽहमुपागत। एवं स्तुतस्तदसरि ग्रहराजो महाबलः। ॐ सं शनैश्चराय नमः। नमः कृष्णाय नीलाय शितिकण्ठनिभाय च। नमः कालाग्निरूपाय कृतान्ताय च वै नमः। नमो निमांसहेदाय दीर्घश्मश्रुजटाय च। नमो विशालनेत्राय शुष्कोदर्भयाकृते। नमः पुष्कलगात्राय स्थूलोरोणैथ वै नमः। नमो दीर्घाय शुष्काय कालद्रष्ट नमोऽस्तु ते। नमस्ते कोटराक्षाय दुर्नरीक्षाय वै नमः। नमो घोराय रौद्राय भीषणाय कपालिने। नमस्ते सर्वभक्षाय वलिमुखाय नमोऽस्तु ते। सर्वपुत्र नमस्तेस्तु भास्करे भयदाय च। अघोदृष्टिः नमस्तेस्तु संवतर्क नमोऽस्तु ते। नमो मन्दगते तुभ्यं निरिस्त्रणाय नमोऽस्तु ते। तपसा दग्धदेहाय नित्यं योगरताय च। नमो नित्यं क्षुधार्ताय अतृप्ताय च वै नमः। ज्ञानचक्षुर्नमस्तेस्तु कश्यपात्मजसूनवे। तुष्टो ददासि वै राज्यं रुष्टो हसि तत्क्षणात्। देवासुरमनुष्याश्च सिद्धिविद्याधरो रगः। त्वया विलोकिताः सर्वे नासंयान्ति समूलतः। प्रसाद कुरु मे देव वाराहोऽहमुपागत। एवं स्तुतस्तदसरि ग्रहराजो महाबलः। ॐ सं शनैश्चराय नमः। नमः कृष्णाय नीलाय शितिकण्ठनिभाय च। नमः कालाग्निरूपाय कृतान्ताय च वै नमः। नमो निमांसहेदाय दीर्घश्मश्रुजटाय च। नमो विशालनेत्राय शुष्कोदर्भयाकृते। नमः पुष्कलगात्राय स्थूलोरोणैथ वै नमः। नमो दीर्घाय शुष्काय कालद्रष्ट नमोऽस्तु ते। नमस्ते कोटराक्षाय दुर्नरीक्षाय वै नमः। नमो घोराय रौद्राय भीषणाय कपालिने। नमस्ते सर्वभक्षाय वलिमुखाय नमोऽस्तु ते। सर्वपुत्र नमस्तेस्तु भास्करे भयदाय च। अघोदृष्टिः नमस्तेस्तु संवतर्क नमोऽस्तु ते। नमो मन्दगते तुभ्यं निरिस्त्रणाय नमोऽस्तु ते। तपसा दग्धदेहाय नित्यं योगरताय च। नमो नित्यं क्षुधार्ताय अतृप्ताय च वै नमः। ज्ञानचक्षुर्नमस्तेस्तु कश्यपात्मजसूनवे। तुष्टो ददासि वै राज्यं रुष्टो हसि तत्क्षणात्। देवासुरमनुष्याश्च सिद्धिविद्याधरो रगः। त्वया विलोकिताः सर्वे नासंयान्ति समूलतः। प्रसाद कुरु मे देव वाराहोऽहमुपागत। एवं स्तुतस्तदसरि ग्रहराजो महाबलः। ॐ सं शनैश्चराय नमः। नमः कृष्णाय नीलाय शितिकण्ठनिभाय च। नमः कालाग्निरूपाय कृतान्ताय च वै नमः। नमो निमांसहेदाय दीर्घश्मश्रुजटाय च। नमो विशालनेत्राय शुष्कोदर्भयाकृते। नमः पुष्कलगात्राय स्थूलोरोणैथ वै नमः। नमो दीर्घाय शुष्काय कालद्रष्ट नमोऽस्तु ते। नमस्ते कोटराक्षाय दुर्नरीक्षाय वै नमः। नमो घोराय रौद्राय भीषणाय कपालिने। नमस्ते सर्वभक्षाय वलिमुखाय नमोऽस्तु ते। सर्वपुत्र नमस्तेस्तु भास्करे भयदाय च। अघोदृष्टिः नमस्तेस्तु संवतर्क नमोऽस्तु ते। नमो मन्दगते तुभ्यं निरिस्त्रणाय नमोऽस्तु ते। तपसा दग्धदेहाय नित्यं योगरताय च। नमो नित्यं क्षुधार्ताय अतृप्ताय च वै नमः। ज्ञानचक्षुर्नमस्तेस्तु कश्यपात्मजसूनवे। तुष्टो ददासि वै राज्यं रुष्टो हसि तत्क्षणात्। देवासुरमनुष्याश्च सिद्धिविद्याधरोरगः। त्वया विलोकिताः सर्वे नासंयान्ति समूलतः। प्रसाद कुरु मे देव वाराहोऽहमुपागत। एवं स्तुतस्तदसरि ग्रहराजो महाबलः। ॐ सं शनैश्चराय नमः। नमः कृष्णाय नीलाय शितिकण्ठनिभाय च। नमः कालाग्निरूपाय कृतान्ताय च वै नमः। नमो निमांसहेदाय दीर्घश्मश्रुजटाय च। नमो विशालनेत्राय शुष्कोदर्भयाकृते। नमः पुष्कलगात्राय स्थूलोरोणैथ वै नमः। नमो दीर्घाय शुष्काय कालद्रष्ट नमोऽस्तु ते। नमस्ते कोटराक्षाय दुर्नरीक्षाय वै नमः। नमो घोराय रौद्राय भीषणाय कपालिने। नमस्ते सर्वभक्षाय वलिमुखाय नमोऽस्तु ते। सर्वपुत्र नमस्तेस्तु भास्करे भयदाय च। अघोदृष्टिः नमस्तेस्तु संवतर्क नमोऽस्तु ते। नमो मन्दगते तुभ्यं निरिस्त्रणाय नमोऽस्तु ते। तपसा दग्धदेहाय नित्यं योगरताय च। नमो नित्यं क्षुधार्ताय अतृप्ताय च वै नमः। ज्ञानचक्षुर्नमस्तेस्तु कश्यपात्मजसूनवे। तुष्टो ददासि वै राज्यं रुष्टो हसि तत्क्षणात्। देवासुरमनुष्याश्च सिद्धिविद्याधरोरगः। त्वया विलोकिताः सर्वे नासंयान्ति समूलतः। प्रसाद कुरु मे देव वाराहोऽहमुपागत। एवं स्तुतस्तदसरि ग्रहराजो महाबलः। ॐ सं शनैश्चराय नमः। नमः कृष्णाय नीलाय शितिकण्ठनिभाय च। नमः कालाग्निरूपाय कृतान्ताय च वै नमः। नमो निमांसहेदाय दीर्घश्मश्रुजटाय च। नमो विशालनेत्राय शुष्कोदर्भयाकृते। नमः पुष्कलगात्राय स्थूलोरोणैथ वै नमः। नमो दीर्घाय शुष्काय कालद्रष्ट नमोऽस्तु ते। नमस्ते कोटराक्षाय दुर्नरीक्षाय वै नमः। नमो घोराय रौद्राय भीषणाय कपालिने। नमस्ते सर्वभक्षाय वलिमुखाय नमोऽस्तु ते। सर्वपुत्र नमस्तेस्तु भास्करे भयदाय च। अघोदृष्टिः नमस्तेस्तु संवतर्क नमोऽस्तु ते। नमो मन्दगते तुभ्यं निरिस्त्रणाय नमोऽस्तु ते। तपसा दग्धदेहाय नित्यं योगरताय च। नमो नित्यं क्षुधार्ताय अतृप्ताय च वै नमः। ज्ञानचक्षुर्नमस्तेस्तु कश्यपात्मजसूनवे। तुष्टो ददासि वै राज्यं रुष्टो हसि तत्क्षणात्। देवासुरमनुष्याश्च सिद्धिविद्याधरोरगः। त्वया विलोकिताः सर्वे नासंयान्ति समूलतः। प्रसाद कुरु मे देव वाराहोऽहमुपागत। एवं स्तुतस्तदसरि ग्रहराजो महाबलः। ॐ सं शनैश्चराय नमः। इति श्री दशरथकृत शनि स्तोत्रं सम्पूर्णम्।